नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र दुर्गा आदौ प्रमुखवार्ताः ന്യൂസ് ഹെഡ്ലൈൻസ് ബ്രോട്ട് യു ബൈ ആർജി നല്ലെണ്ണ. ആർജിക്കാം നല്ലൊരു പ്രാർത്ഥനാശീലം. രമേശ് ആർജി നല്ലെണ്ണ. गत दशवर्षम् अभवत् वनवासी समुदायः निर्धन कुटुम्बानां युवानां महिलानां च विकासाय प्राथमिकानाम् अदाद झारखण्डदेशस्य कृते कार्यं कृतवान् इति प्रधानमन्त्री नरेन्द्रमोदी 724 पूर्वं देशस्य विकासः करणीयः. केवलं नवकेरल संस्थानम् अभियाने एव सर्वकारेण 10 कोटि रूप्यकाणि व्ययितानि. पोस्टर मुद्रण लघुलेखां सिद्धं कर्तुं क्षणपत्रं निर्माणाय च कोटिशः रूप्यकाणि अनुमितम्. आयुधपरिशीलनाय शिबिराणां कृते 10.9 कोटि रूप्यकाणि संग्रह्यति स्म इति प्रमाणं प्राप्तम्. NIA सभायाः आच्छादनेन प्रयोगस्य परिशिक्षणं दत्तम् आसीत्. वार्ताः विस्तरेण. आयुधपरिशीलनाय शिबिराणां कृते 10.9 कोटि रूप्यकाणि संगृह्यति स्म इति प्रमाणं प्राप्तं. NIA सभायाः आच्छादनेन प्रयोगस्य परिशिक्षणं दत्तम् आसीत्. बेङ्गलूरु तेलङ्गाना इत्यादि देशयोः युवानां कृते केरळदेशस्य नेतारः शस्त्रपरीक्षणं दत्तवन्तः इति NIA बेङ्गलूरु नगरस्य विशेषन्यायालये उक्तम् आसीत्. कर्णाटकायां पॉपुलर फंड विभागस्य प्रान्तीय अध्यक्षाः नसीर भाषा तस्य सहायिजनाः तेषाम् आरक्षकाः विभागात् बहिरागमनस्य आरक्षकायां विरुद्धसमर्पितपत्रिकायां भीकरसंस्थायाः युद्धपठनशिबिरसम्बन्धी अधिकानि विवरणानि अन्वेषणसन्ध्ये न्यायालये दत्तमस्ति. युद्धपठनशिबिरार्थं पॉपुलर फंड विभागेन 10,00,000 कोटि रूप्यकाणि अन्यायेन समाहृतम् आसीत्. एतस्य सूचनाः प्राप्ताः अनेन साकम् अनेकाः जनाः कारागृहम् आगच्छन्ति इत्यपि बेङ्गलूरु विशेषन्यायालये NIA व्यक्तम् अकरोत्. बेङ्गलूरु तेलङ्गाना संस्थानेषु जनेभ्यः आयुधपरिशीलनं दत्तवन्तः अवोचत्. भिन्नभिन्नमेलनाः पृष्ठतः युद्धपरिशीलनं बहवः प्राप्तवन्तः इति PFI नेतरः. तत्र कुत्र अपि अक्रमे अन्तर्भूताः चेत् हैन्दवनेतृमारयितुं प्रतिसम्पर्कं च आह्वानम् अकरोत्. PFI विभागः RSS जनाः हिन्दुनेतारः अपि शत्रुपक्षे सन्ति इति PFI जनानां चिन्तनं. भारत 47-अधिक-2000 वर्षे हैन्दवभारतस्वातन्त्र्यं करेत्य इस्लामिकभारतसंविधानं संस्थापयितुं लक्ष्यं कृत्वा आसीत्. एतेषाम् आशयप्रचरणशिल्पशालाः तादृशवर्गाः पॉपुलर फंड विभागेन कृत्वा आसीत् इति अन्वेषणविभागेन व्यक्तम् अकरोत्. वार्तादलं जनम्. गत दशवर्षम् अभवत् वनवासी समुदायः निर्धनकुटुम्बानां युवानां महिलानां च विकासाय प्राथमिकताम् अदाद झारखण्डदेशस्य कृते कार्यं कुर्वन् इति प्रधानमन्त्री नरेन्द्रमोदी 724 पूर्वं देशस्य विकासः करणीयः. अक्टोबर्-डिसेम्बर् मासस्य त्रैमासिकस्य अर्थवृद्धेः दृढः 8.4% आसीत् इति झारखण्डदेशस्य धनबाद सिन्द्री स्थाने प्रचलितमेलने प्रधानमन्त्री नरेन्द्रमोदी अवदत्. आज भारत दुनिया की सबसे तेजी से आगे बढ़ती अर्थव्यवस्था वाले देशों में है. आपने देखा होगा कल ही अर्थव्यवस्था के जो आंकड़े आए हैं वो बहुत ही उत्साह भरने वाले हैं. भारत ने सारे अनुमानों से और बेहतर प्रदर्शन करते हुए अक्टूबर से दिसंबर के क्वार्टर में 8.4% 8.4% की विकास दर हासिल करके दिखाई है. ये दिखाता है कि भारत का सामर्थ्य कितनी तेजी से बढ़ रहा है. इसी गति से आगे बढ़ते हुए ही हमारा देश विकसित बनेगा. केवलं नवकेरल संस्थानम् अभियाने एव सर्वकारेण 10 कोटि रूप्यकाणि व्ययितानि. पोस्टर मुद्रणाय लघुलेखां सिद्धं कर्तुं क्षणपत्रं निर्माणाय च कोटिशः रूप्यकाणि अनुमितम्. क्षेम पेन्शन् वितरणस्य स्थितस्य 7 मासः अतीतः अपि सर्वकारेण कार्यवाही न कृता. कोटिशः रूप्यकाणि च रेखयति.
तस्मिन्नेव काले केन्द्रेण अनुमित 4,00 कोटिरूप्यकाणि सर्वकारेण प्राप्त GST मूल्यं च समावेशयति। കേരള വാർദ്ധക്യകാല സഹായധനം സ്ഥഗിതം ഭൂത്വാ 7 മാസാः अधीताः। औषधाय तदा नित्यव्ययाय च वार्धक्ये वेतनम् आश्रयं कृत्वा बहवः जनाः प्रतीक्षायां जीवन्ति। तदृशावस्थायां केरळ सर्वकारस्य नवकेरळसदस्सः अनुबन्धि अमितव्ययाः परस्यप्रचरणार्थं सियाप्ट् विभागाय 100 कोटिरूप्यकाणि परिवर्तनानि सन्ति। पोस्टर निर्माणाय 75 लक्षाधिककोटिद्वयं रूप्यकाणि तथा बोषर् निर्माणाय 55 लक्षाधिकं 4 कोटिरूप्यकाणि, क्षणपत्र निर्माणाय 85 लक्षाधिक 1 कोटिरूप्यकाणां व्यय च अभवन्। एतादृश दुरित अवसरे मुख्यमन्त्रिणः तथा अन्यमन्त्रिजनानां च औद्योगिकवसतेः नवीकरणाय 50 लक्षं रूप्यकाणाम् अपि परिवर्तनम् अकरोत्। मूषकादिप्राणीनाम् उपद्रव अस्ति इति उक्त्वा आसीत् 50 लक्षं रूप्यकाणां व्ययं। केरळस्य साമ്പत्तिकप्रतिसन्धेः कारणं केन्द्रविहितस्य अभावः इति केरळसर्वकारस्य वादाः। परन्तु केन्द्रात् अनुमित 4,00 कोटिरूप्यकाणि संस्थानं स्वीकृत्य 37,700,2,000 कोटिरूप्यकाणि केन्द्रविहिताय उपरि GST विहितं द्वारा अपि प्राप्तम् आसीत्। अस्य मासस्य व्ययार्थं 20,000 कोटिरूप्यकाणि आवश्यकानि इत्यस्मिन् एव अवसरे एतादृश अमितव्ययं कृत्वा धनस्य न्यूनताविषयं केन्द्रसर्वकारस्य उपरि संस्थाप्ये स्वीय औद्योगिकमोताद् जनान् पञ्चयति संस्थानसर्वकाराः। वार्तादलं जनम्। भाजपायाः प्रथमचरणस्य लोकसभानिर्वाचनस्य अभ्यर्थीनां सूच्या अद्य घोषितः। अभ्यर्थीनां निर्णयार्थं गतरात्रौ भाजपा केन्द्रीयनिर्वाचनस्य समितिः प्रातः 3:30 समाप्तं। प्रथमचरणस्य अभ्यर्थिनः घोषिताः भविष्यन्ति। केरळसहितम् अभ्यर्थीनां प्रथमघट्टे प्रख्यापयति। चलच्चित्रकाराः क्रीडाक्षेत्रेभ्यः अभ्यर्थीसूच्यौ स्थानं प्राप्नुवन्तः। മലബാർ ദേവസ്വം ബോർഡ് തൃശൂർ കപ്ലങ്ങാട് ദേവി മന്ദിരस्य അതിക്രമणस्य कदमः पराजयः अस्ति। मलबार मन्दिरस्य कार्याधिकरणं नियमं कृतं घटना सर्वोच्चन्यायालयेन आदेशः स्थगितः। गतदिने आरक्षकाणां सह मन्दिरस्य अतिक्रमणं कर्तुं प्रयत्नः कृतः। 500-200 संयुक्त आरक्षक विभाग जल आयुधेन साकं गतदिने अधिप्रातः क्षेत्रं स्वीकर्तुं मन्दिरं स्वीकर्तुं मन्दिरसमीपं प्राप्तवन्तः। पश्चात् भक्तजनाः प्रतिरोधं कृते अवसरे उद्योगस्थाः प्रतिविधवन्तः। क्षेत्रस्य अधिकारविषये अधुना न्यायालयस्य परिगणनाय वर्तते। अस्मिन् अवसरे क्षेत्रस्य स्थाने आनेतुं मलबार देवस्य विभागेन प्रयत्नाः कृताः। मलबार देवस्य विभागस्य प्रवर्तनेन क्षेत्र ट्रस्ट सर्वोच्चन्यायालये प्राप्तवान् आसीत्। पश्चात् क्षेत्रनूतनाय एक्सिक्यूटिव ऑफिसर् इत्यस्मिन् स्थाने किञ्चित् अयं नियुज्य मलबार देवस्य विभागस्य निर्देशाः उच्चन्यायालये स्थगितुं कृतम् आसीत्। जस्टिस् MM सुन्दरेश SV भट्ट इत्ययम् अत्युच्चन्यायालय विभागः अस्य स्थगनं निर्देशम् अकरोत्। विषये प्रतिपक्ष विद्यमानेभ्यः अत्युच्चन्यायालयेन सूचनापत्रं प्रेषितमासीत्। किमपि विभागेदं क्षेत्रदेवस्य विभागाय न दीयते इति निश्चयदार्ढ्ये अस्ति। भक्तजनाः क्षेत्रं सुरक्षयितुं सर्वं मिलित्वा भवामः इति हैन्दवसङ्घटना अपि व्यक्तयत्। वार्तादलं जनम्। वार्तासंस्कृतम् अत्र सम्बद्धते। अग्रिमवार्तासंस्कृतं श्वः सायं 5:15 अधिकवार्तानां दृश्यानां कृते जनntv.com सन्दृश्यतां। शुभं भूयात्।